शत्रु आपसे प्राण की भीख मांगेगा और शत्रु आपसे नहीं बचेगा। सिर्फ आपको एक बार श्री बगलामुखी वर्ण कवच स्तोत्र का पाठ का श्रवण करना है। इसके सुनने मात्र से ही आपके शत्रुओं का सर्वनाश हो जाएगा और जन्म जन्मांतरों तक शत्रु आपसे भयभीत रहेंगे। श्री बगलामुखी माता स्वयं आपकी कवच की तरह रक्षा करेंगी और आपके शत्रुओं का दमन करती जाएंगी। अब विलंब ना करते हुए हम श्री बगलामुखी माता का वर्ण कवच स्तोत्र प्रारंभ करते हैं। इसको ध्यान पूर्वक सुने। श्री गणेशाय नमः। अस्य श्री बगलामुखी वर्ण कवचस्य श्री परमेश्वर ऋषिः अनुष्टुप छन्दः श्री बगलामुखी देवता। ओम बीजं ह्लीं शक्तिः स्वाहा कीलकं बगला प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम् जिह्वाग्रमादाय करेण देवीं वामेन त्रिशूल परिपीडयन्तीं गदाभिघातेन च दक्षिणेन पीताम्बराढ्यां द्विभुजां नमामि। ॐ प्रणवो मे शिरः पातु ललाटे ह्लीं सदावतु वकारो भ्रूयुगं पातु गकारः पातु लोचने लकारः पातु मे जिह्वां मुकारं पातु मे श्रुतिं खीकारं पातु मे तालुं सकारं चिबुकं तथा वकारः पातु मे कंठं स्कन्धौ पातु दकारकः बाहुष्टकारकः पातु करो पातु नकारकः स्तनो वकारकः पातु चकारो हृदयं मम मकारः पातु मे नाभौ खकारो जठरं मम कुक्षिं पकारकः पातु दकारः पातु मे कटिं स्तकारो जघनं पातु भकारः पातु मे गुदं गुह्यं यकारकः पातु जकारो बतु जानुनी उरुह वकारकः पातु गुल्फौ पातु ककारकः पादौ लकारकः पातु यकारोच्चिति सर्वदा बुकारः पातु रोमाणि धिकारस्तु त्वचं तथा विकारः पातु सर्वाङ्गे नकारः पातु सर्वदा प्राच्यां सकारकः पातु दक्षिणाशां यकारकः वारुणीं ह्लीं सदा पातु कौवीर्यां प्रणवेन तु भूमौ स्वाकारकः पातु हकारोर्ध्वं सदावतु ब्रह्मास्त्रदेवता पातु सर्वाङ्गे सर्वसन्धिषु इति ते कथितं देवी दिव्यमङ्गपञ्जरम् आयुरारोग्यसिद्ध्यर्थं महदैश्वर्यदायकं लिखित्वा ताडपत्रे तु कंठे बाहौ च धारयेत् देवासुरपिशाचेभ्यो भयं तस्य न हि क्वचित् कर्मणेन सन्दर्शो त्रिषु लोकेषु सिद्ध्यते महाभये राजेतु शतवारं पठेदहं ग्रहे रणे विवादे च सर्वापत्ति विमुच्यते एतत् कवचमज्ञात्वा यो ब्रह्मास्त्रमुपासते न तस्य सिद्ध्यते मन्त्रः कल्पकोटिशतेरपि। श्रीगणेशाय नमः। अस्य श्रीबगलामुखी वर्णकवचस्य श्रीपरमेश्वर ऋषिः अनुष्टुप छन्दः श्रीबगलामुखी देवता। ओम बीजं ह्लीं शक्तिः स्वाहा कीलकं बगला प्रसाद सिद्ध्यर्थे जपे विनियोगः।
अथ ध्यानम् जिह्वाग्रमादाय करेण देवीं वामेन त्रिशूल परिपीडयन्तीं गदाभिघातेन च दक्षिणेन पीताम्बराढ्यां द्विभुजां नमामि। ॐ प्रणवो मे शिरः पातु ललाटे ह्लीं सदावतु वकारो भ्रूयुगं पातु गकारः पातु लोचने लकारः पातु मे जिह्वां मुकारं पातु मे श्रुतिं खीकारं पातु मे तालुं शकारं चिबुकं तथा वकारः पातु मे कण्ठं स्कन्धौ पातु दकारकः बाहुष्टकारकः पातु करो पातु नकारकः स्तनो वकारकः पातु चकारो हृदयं मम मकारः पातु मे नाभौ खकारो जठरं मम कुक्षिं पकारकः पातु दकारः पातु मे कटिं स्तकारो जघनं पातु भकारः पातु मे गुदं गुह्यं यकारकः पातु जकारो बतु जानुनी उरुह वकारकः पातु गुल्फौ पातु ककारकः पादौ लकारकः पातु यकारोच्छिति सर्वदा बुकारः पातु रोमाणि धिकारस्तु त्वचं तथा विकारः पातु सर्वाङ्गे नकारः पातु सर्वदा प्राच्यां शकारकः पातु दक्षिणाशां यकारकः वारुणीं ह्लीं सदा पातु कौवीर्यां प्रणवेन तु भूमौ स्वाकारकः पातु हकारोर्ध्वं सदावतु ब्रह्मास्त्रदेवता पातु सर्वाङ्गे सर्वसन्धिषु इति ते कथितं देवी दिव्यमङ्गपञ्जरम् आयुरारोग्यसिद्ध्यर्थं महदैश्वर्यदायकं लिखित्वा ताडपत्रे तु कण्ठे बाहौ च धारयेत् देवासुरपिशाचेभ्यो भयं तस्य न हि क्वचित् कर्मणेन सन्दर्शो त्रिषु लोकेषु सिद्ध्यते महाभये राजेतु शतवारं पठेदहं ग्रहिरणे विवादे च सर्वापत्ति विमुच्यते एतत् कवचमज्ञात्वा यो ब्रह्मास्त्रमुपासते न तस्य सिद्ध्यते मन्त्रः कल्पकोटिशतेरपि श्रीगणेशाय नमः। अस्य श्रीबगलामुखी वर्णकवचस्य श्रीपरमेश्वर ऋषिः अनुष्टुप्छन्दः श्रीबगलामुखी देवता ॐ बीजं ह्लीं शक्तिः स्वाहा कीलकं बगलाप्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम् जिह्वाग्रमादाय करेण देवीं वामेन त्रिशूल परिपीडयन्तीं गदाभिघातेन च दक्षिणेन पीताम्बराढ्यां द्विभुजां नमामि। ॐ प्रणवो मे शिरः पातु ललाटे ह्लीं सदावतु वकारो भ्रूयुगं पातु गकारः पातु लोचने लकारः पातु मे जिह्वां मुकारं पातु मे श्रुतिं खीकारं पातु मे तालुं शकारं चिबुकं तथा वकारः पातु मे कण्ठं
स्कन्धौ पातु दकारकः बाहुष्टकारकः पातु करौ पातु नकारकः स्तनो वकारकः पातु चकारो हृदयं मम मकारः पातु मे नाभौ खकारो जठरं मम कुक्षिं पकारकः पातु दकारः पातु मे कटिं स्तकारो जघनं पातु भकारः पातु मे गुदं गुह्यं यकारकः पातु जकारो बतु जानुनी उरुह वकारकः पातु गुल्फौ पातु ककारकः पादौ लकारकः पातु यकारोच्चिति सर्वदा बुकारः पातु रोमाणि धिकारस्तु त्वचं तथा विकारः पातु सर्वाङ्गे नकारः पातु सर्वदा प्राच्यां शकारकः पातु दक्षिणाशां यकारकः वारुणीं ह्लीं सदा पातु कौवीर्यां प्रणवेन तु भूमौ स्वाकारकः पातु हकारोर्ध्वं सदावतु ब्रह्मास्त्रदेवता पातु सर्वाङ्गे सर्वसन्धिषु इति ते कथितं देवी दिव्यमङ्गपञ्जरम् आयुरारोग्यसिद्ध्यर्थं महदैश्वर्यदायकं लिखित्वा ताडपत्रे तु कण्ठे बाहौ च धारयेत् देवासुरपिशाचेभ्यो भयं तस्य न हि क्वचित् कर्मणेन सन्दर्शो त्रिषु लोकेषु सिद्ध्यते महाभये राजेतु शतवारं पठेदहं ग्रहे रणे विवादे च सर्वापत्ति विमुच्यते एतत् कवचमज्ञात्वा यो ब्रह्मास्त्रमुपासते न तस्य सिद्ध्यते मन्त्रः कल्पकोटिशतेरपि श्रीगणेशाय नमः। अस्य श्रीबगलामुखी वर्णकवचस्य श्रीपरमेश्वर ऋषिः अनुष्टुप्छन्दः श्रीबगलामुखी देवता ॐ बीजं ह्लीं शक्तिः स्वाहा कीलकं बगलाप्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम् जिह्वाग्रमादाय करेण देवीं वामेन त्रिशून् परिपीडयन्तीं गदाभिघातेन च दक्षिणेन पीताम्बराढ्यां द्विभुजां नमामि। ॐ प्रणवो मे शिरः पातु ललाटे ह्लीं सदावतु वकारो भ्रूयुगं पातु गकारः पातु लोचने लकारः पातु मे जिह्वां मुकारं पातु मे श्रुतिं खीकारं पातु मे तालुं सकारं चिबुकं तथा वकारः पातु मे कण्ठं स्कन्धौ पातु दकारकः बाहुष्टकारकः पातु करौ पातु नकारकः स्तनो वकारकः पातु चकारो हृदयं मम मकारः पातु मे नाभौ खकारो जठरं मम कुक्षिं पकारकः पातु दकारः पातु मे कटिं स्तकारो जघनं पातु भकारः पातु मे गुदं गुह्यं यकारकः पातु जकारो बतु जानुनी
उरुह वकारकः पातु गुल्फौ पातु ककारकः पादौ लकारकः पातु यकारोच्छिति सर्वदा बुकारः पातु रोमाणि धिकाररस्तु त्वचं तथा विकारः पातु सर्वाङ्गे नकारः पातु सर्वदा प्राच्यां शकारकः पातु दक्षिणाशां यकारकः वारुणीं ह्लीं सदा पातु कौवीर्यां प्रणवेन तु भूमौ स्वाकारकः पातु हकारोर्ध्वं सदावतु ब्रह्मास्त्रदेवता पातु सर्वाङ्गे सर्वसन्धिषु इति ते कथितं देवी दिव्यमङ्गपञ्जरम् आयुरारोग्यसिद्ध्यर्थं महदैश्वर्यदायकं लिखित्वा ताडपत्रे तु कण्ठे बाहौ च धारयेत् देवासुरपिशाचेभ्यो भयं तस्य न हि क्वचित् कर्मणेन सन्दर्शो त्रिषु लोकेषु सिद्ध्यते महाभये राजेतु शतवारं पठेदहं ग्रहे रणे विवादे च सर्वापत्ति विमुच्यते एतत् कवचमज्ञात्वा यो ब्रह्मास्त्रमुपासते न तस्य सिद्ध्यते मन्त्रः कल्पकोटिशतेरपि श्रीगणेशाय नमः। अस्य श्रीबगलामुखी वर्णकवचस्य श्रीपरमेश्वर ऋषिः अनुष्टुप्छन्दः श्रीबगलामुखी देवता ॐ बीजं ह्लीं शक्तिः स्वाहा कीलकं बगलाप्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम् जिह्वाग्रमादाय करेण देवीं वामेन त्रिशून् परिपीडयन्तीं गदाभिघातेन च दक्षिणेन पीताम्बराढ्यां द्विभुजां नमामि। ॐ प्रणवो मे शिरः पातु ललाटे ह्लीं सदावतु वकारो भ्रूयुगं पातु गकारः पातु लोचने लकारः पातु मे जिह्वां मुकारं पातु मे श्रुतिं खीकारं पातु मे तालुं शकारं चिबुकं तथा वकारः पातु मे कण्ठं स्कन्धौ पातु दकारकः बाहुष्टकारकः पातु करौ पातु नकारकः स्तनो वकारकः पातु चकारो हृदयं मम मकारः पातु मे नाभौ खकारो जठरं मम कुक्षिं पकारकः पातु दकारः पातु मे कटिं स्तकारो जघनं पातु भकारः पातु मे गुदं गुह्यं यकारकः पातु जकारो बतु जानुनी उरुह वकारकः पातु गुल्फौ पातु ककारकः पादौ लकारकः पातु यकारोच्छिति सर्वदा बुकारः पातु रोमाणि धिकाररस्तु त्वचं तथा विकारः पातु सर्वाङ्गे नकारः पातु सर्वदा प्राच्यां शकारकः पातु दक्षिणाशां यकारकः वारुणीं ह्लीं सदा पातु कौवीर्यां प्रणवेन तु भूमौ स्वाकारकः पातु हकारोर्ध्वं सदावतु ब्रह्मास्त्रदेवता पातु सर्वाङ्गे सर्वसन्धिषु इति ते कथितं देवी
दिव्यमङ्गपञ्जरम् आयुरारोग्यसिद्ध्यर्थं महदैश्वर्यदायकं लिखित्वा ताडपत्रे तु कण्ठे बाहौ च धारयेत् देवासुरपिशाचेभ्यो भयं तस्य न हि क्वचित् कर्मणेन सन्दर्शो त्रिषु लोकेषु सिद्ध्यते महाभये राजे तु शतवारं पठेदहं गृहे रणे विवादे च सर्वापत्ति विमुच्यते एतत् कवचमज्ञात्वा यो ब्रह्मास्त्रमुपासते न तस्य सिद्ध्यते मन्त्रः कल्पकोटिशतेरपि इति श्री ईश्वर पार्वती संवादे बगला वर्णकवचम संपूर्णं। बोलिए बगलामुखी मैया की जय हो। आप सभी लोगों को इस वीडियो के अंत में अपना कमेंट बॉक्स में एक कमेंट जरूर लिखें और इस कमेंट को भर भर के लाइक करें, जिससे मुझे प्रेरणा मिलेगी आप लोगों के लिए ऐसी ही वीडियो बनाने में। आज के लिए इतना ही। जय श्री बगलामुखी मैया की जय हो।